पवनपुरेश भागवताष्टक गुरुरूपेण यो नित्यम् शरीरे वायुमन्दिरे विराजते स्वयं ज्योतिः गुरुवातपतिं भजे जन्माद्या षडिमे भावाः यस्मिन्नास्ति चिदात्मके तेन वेदांश्च यः कस्मै गुरुवाताधिपम् भजे अन्वयव्यतिरेकाभ्याम् सर्वावस्थासु सर्वदा अर्थेषु अभिज्ञम् जानन्ति स्वप्रकाशतनुम् भजे मुह्यन्ति सूरयोऽप्यस्मिन् छिन्वन्तो जलमूषरे दृश्ये द्रष्टारमिच्छन्तः तमन्तर्ज्योतिराश्रये सुषुति स्वप्नजागृद्भ मृत्तिरन्वर्गो दृश्य से यस्मिन् नाराणम भजे स्वधा स्व्रकाशन अर्थु ये कचिदात्मक व्यावृत्ता स्वुवृत् श्रीपतिं गुरुमाश्रये सन्मात्रं निर्मलं शुद्धम् अनावृतम् अकल्मषम् गुरुमारुतवन्द्यं तं स्वात्मज्योतिरुपास्महे ब्रह्मणे दर्शितं पूर्वम् ब्रह्म परम् श्रूयते मन्दिरे यस्य वेदमूर्तिमहम् भजे